बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री राधा कृष्णाभ्याम नमः। श्रीमद्भागवते चतुर्थ स्कंधे अथ विंशो अध्यायः। मैत्रेय उवाच। भगवानपि वैकुण्ठः साकं मघवता विभुः यज्ञैर्यज्ञपतिस्तुष्टो यज्ञभुक्तं भाषत। श्री भगवान उवाच। एष ते कारसीद्भङ्गं हयमेधशतस्य क्षमापयत आत्मानम् अमुष्य क्षन्तुमर्हसि। सुधियः साधवो लोके नरदेव नरोत्तमाः नाभिद्रुह्यन्ति भूतेभ्यो यर्हिनात्मा कलेवरं। पुरुषा यदि मुह्यन्ति त्वादृशा देवमायया श्रम एव परं जातो दीर्घया वृद्धसेवया। अतः कायमिमं विद्वान् विद्याकामकर्मभिः आरब्ध इति नैवास्मिन् प्रतिबुद्धोऽनुसज्जते। असंसक्तः शरीरेऽस्मिन् अमुनोत्पादिते ग्रहे अपत्ये द्रविणे वापि कः कुर्यान्ममतां बुधः। एकः शुद्धः स्वयं ज्योतिर्निर्गुणोऽसौ गुणाश्रयः सर्वगुणावृतः साक्षी निरात्मात्मात्मनः परः। य एवं सन्तमात्मानम् आत्मस्थं वेद पुरुषः नाज्यते प्रकृतिस्थो अपि तद्गुणैः समैः स्थितः। यः स्वधर्मेण मां नित्यं निराशीः श्रद्धान्वितः भजते शनकैस्तस्य मनोराजन् प्रसीदति। परित्यक्तगुणः सम्यग् दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्म कैवल्यमश्नुते। उदासीनमिवाध्यक्षं द्रव्यज्ञानक्रियात्मनां कूटस्थमिमात्मानं यो वेदाप्नोति शोभनम्। भिन्नस्य लिङ्गस्य गुणप्रवाहो द्रव्ये क्रियाकारकचेतनात्मनः द्रष्टासु सम्यत्सु विपत्सु द्रष्टासु सम्पत्सु विपत्सु सूर्यो न विक्रियन्ते मयि बद्धसौहृदाः। समः समानोत्तम मध्यमाधमः सुखे च दुःखे च जितेन्द्रियाश्रयः क्लृप्ताखिललोकसंयुतो विधत्स्ववीराखिललोकरक्षणम्। श्रेयः प्रजापालनमेव राज्ञो यत् साम्पराये सुकृतात् षष्ठमंशं हर्तान्यथा हृतपुण्यः प्रजानां रक्षिता करहारोघमिति। एवं द्विजाग्रयानुमतानुव्रत धर्मप्रधानोऽन्यतमो वितास्याः ह्रस्वेन कालेन ग्रहोपयातान् द्रष्टासि सिद्धान् ननुरक्तलोकः। वरं च मत कञ्चन मानवेन्द्र व्रणीष्वतेऽहं गुणशीलयन्त्रितः नाहं मखैवैर सुलभस्तपोभिर्योगेन वा यत् संचेतवर्ति। श्री मैत्रेय उवाच। स इत्थं लोकगुरुणा विश्वक्सेनेन विश्वजित् अनुशासित आदेशं शिरसा जग्रहे हरेः। स्पृशन्तं पादयोः प्रेम्णा व्रीडितं स्वेन कर्मणा
सत्क्रतुं परिष्वज्य विद्वेषं विससर्जः भगवानथ विश्वात्मा प्रथुनोपहृतार्हणः समुजिहानया भक्त्या गृहीतचरणाम्बुजः प्रस्थानाभिमुखोऽप्येनम् अनुग्रहविलम्बितः पश्यन् पद्मपलासाक्षो नाप्रतस्थेषु हृत्सतां स आदिराजो रचिताञ्जलिर्हरिं विलोकितं नाशकदश्रुलोचनः न किञ्चनोवाच स बाष्पविक्लवो हृदोपगुह्यामुमधादवस्थितः अथावमृज्या शुक्ला विलोकयन् न तृप्तदृग्गोचरमाह पुरुषं पदा स्पृशन्तं क्षितिमंश उन्नते विन्यस्तहस्ताग्रमुरङ्गविद्विषः प्रथुरुवाच वरान् विभो त्वद्वरदेश्वराद्बुधः कथं वृणीते गुणविक्रियात्मनां ये नारकाणामपि सन्ति देहिनां तानि स कैवल्यपते व्रणेन च न कामयेनाथ तदप्यहं क्वचिन् न यत्र युष्मच्चरणाम्बुजासवः महत्त्वमन्तर्हृदयान्मुखच्युतो विधत्स्वकर्णायुतमेष मे वरः स उत्तम श्लोकमहन्मुखच्युतो भवत्पदाम्भोजसुधाकणानिलः स्मृतिं पुनर्विस्मृततत्त्ववर्तमानां को योगिनां नो वितरत्यलम्बरैः यशः शिवं शुश्रव आर्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् कथं गुणज्ञो विरमेद्विना पशुं सीर्यत्प्रवव्रे गुणसङ्ग्रहेच्छया अथा भजे त्वाखिलपुरुषोत्तमं गुणालयं पद्मकरे विलालसः अप्यावयोरेकपतेस्प्रधोः कलि न स्यात् कृतत्वच्चरणैकतानयोः जगज्जनन्यां जगदीशु वैशसं स्यादेव यत् कर्मणिनः समीहितं करोषि फलवगप्युरुदीनवत्सलः स्व एव धिष्णेयभीर्तस्य किं तया भजन्त्यथ त्वामत एव साधवो व्युदस्तमाया गुणविभ्रमोदयं भवत्पदानुस्मरणाद्रते सतां निमित्तमन् यद् भगवन् विद्महे मन्ये गिरं ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमाथयत् वाचा नुतन्त्या यदि ते जनोषिताः कथं पुनः कर्म करोति मोहितः त्वन्माययाद्धा जन ईश खण्डितो यदन्यदाशास्त्रितात्मनो बुधा यथा चरेत् बालहितं पिता स्वयं तथा त्वमेवार्हसि नः समीहितुम्। श्री मैत्रेय उवाच इत्यादिराजेन नुतः स विश्वदृक् तमाह राजन्मयि भक्तिरस्तु ते दृष्टे धीर्मयि ते कृतायया मायां मदीयां तरति स्म दुस्त्यजां तत्त्वं कुरु मयादिष्टं प्रमत्तः प्रजापते मदादेशकरो लोकः सर्वत्राप्नोति शोभनं। श्री मैत्रेय उवाच इति वैन्यस्य राजर्षेः प्रतिनन्द्यार्थवद्वचः पूजितोऽनुगृहीत्वैनं गन्तुं चक्रेच्युतो मतिं देवर्षिपेतृगन्धर्व सिद्धचारणपन्नगाः किन्नराप्सरसो मर्त्याः खगा भूतान्यनेकशः यज्ञेश्वरधिया राज्ञा वाग्वितरणोपमः
भक्ताञ्जलिभक्तितः सभाजिताययुः सर्वे वैकुण्ठानुगतास्ततः भगवानपि राजर्षेः सोपाध्यायस्य चाच्युतः हरन्निव मनोमुष्य स्वधाम प्रत्यपद्यत अदृष्टाय नमस्कृत्य नृपः सन्दर्शितात्मने अव्यक्ताय च देवानां देवाय स्वापुरं ययौ। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे विंशोऽध्याय। बोल वृंदावन बिहारी लाल की जय। अथ एकविंशोऽध्यायः। श्रीमैत्रेय उवाच मौक्तिकैः कुसुमस्रगिर्भर्दुकूलैः स्वर्णतोरणैः महासुरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनागुरुतोयार्द्ररथ्या चत्वरमार्गवत् पुष्पाक्षतफलैस्तोक्मैर्लाजैरर्चिभिरर्चितं सवृन्दैः कदलीस्तम्भैः पूगपोतैः परिष्कृतं तरुपल्लवमालाभिः सर्वतः समलङ्कृतं प्रजास्तं दीपवलिभिः सम्भृतास्ते सुमङ्गलैः अभियुर्मृष्टकन्याश्च मृष्टकुण्डलमण्डिताः शङ्खदुन्दुभिघोषेण ब्रह्मघोषेण चर्त्विजां विवेशभवनं वीरः स्तूयमानो गतस्मयः पूजितः पूजयामास तत्र तत्र महायशाः पौराञ्जानपदास्तांस्तान् प्रीतः प्रियवरप्रदः स एव मादीन्यन्वद्यचेष्टितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् ससासावनिमण्डलं यशः स्फीतं निधायारुरुहे परं पदं। श्रीसूत उवाच तदादिराज्यस्य यशो विजृम्भितं गुणैरशेषैर्गुणवत्सभाजितं छत्ता महाभागवतः सदस्पति कौशारविं प्राह गृह्णन्तुमर्चयन्। श्रीविदुर उवाच सोऽभिषिक्तः प्रलब्धाशेषसुरार्हणः बिभ्रत सा वैष्णवं तेजो बाहवोर्याभ्यां दुदोहगां कोऽन्वस्य कीर्तिं न शृणोत्यभिज्ञो यद्विक्रमोच्छिष्टं शेषभूपाः लोकाः सपाला उपजीवन्ति कामम् अद्यापि तन्मे वद कर्म शुद्धम्। श्री मैत्रेय उवाच गंगा यमुनोर अद्योरन्तारक्षेत्रमावसन् आरब्धानेव बुभुजे भोगान् पुण्यजिहासया सर्वत्रास्खलितादेशः सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुलाद् अन्यत्राच्युतगोत्रतः एकदासीन्महासत्र दीक्षा तत्र दिवौकशां समाजो ब्रह्मर्षीणां च राजर्षीणां च शतम् तस्मिन्नर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः सदशो मध्ये ताराणामुडुराडिव प्रांशुपीनायत भुजो गौरः कञ्जारुणेक्षणः
सुनासः सुमुखः सौम्यः पीनांसः सुद्विजस्मितः व्यूढवक्षा बृहच्छ्रोणिर्बलिवद्गुदलोदरः आवर्तनाभिरोजस्वी काञ्चनोरुरुदग्रपात् सूक्ष्मवक्रासितस्निग्ध मूर्धजः कम्बुकन्धरः महाधनेन्दुकुलाग्रे परिधायोपवीय च व्यञ्जिताशेषगात्रश्री नियमेन्यस्तु भूषणः कृष्णाजिनधरः श्रीमान् कुसुपाणिः कृतोचितः शिशिरस्निग्धताराक्षः समैक्षत समन्ततः ऊचिवानिदमुर्विशः सदा सङ्घर्षयन्निव चारुचित्रपदं श्लक्षणं भ्रष्टं गूढं विक्लवं सर्वेषामुपकारार्थं तदा अनुवदन्निव। श्री राजुवाच सभ्याः शृणुतु भद्रं वः साधवो य इहागताः सत्सु जिज्ञासुभिर्धर्मम् आवेद्यं स्वमनीषितम् अहं दण्डधरो राजा प्रजानामिह योजितः रक्षिता वृत्तिदाः स्वेषु शेतेषु स्थापिता पृथक् तस्य मे तदनुष्ठानात् दानाहुर्ब्रह्मवादिनः लोकाः स्युः कामसन्दोहा यस्य तुष्यति तिष्ठदृक् य उद्धरेत् करं राजा प्रजाधर्मेष्वशिक्षयन् प्रजानां समलं भुङ्क्ते भगं चाश्वं जहाति सः तत्प्रजाभर्तुपिण्डार्थं स्वार्थमेवानसूयवः कुरुताधोक्षजधिर्यस्तर्हि मेऽनुग्रहः कृतः यूयम् कर्तुः यूयं तदनुमोदध्वं पितृदेवर्षयो मलाः कर्तुः शास्तुरनुज्ञातुस्तुल्यं यत्प्रेत्य तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिदर्हसत्तमाः इहामूत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद्भुवः मनोरुत्थानपादस्य ध्रुवस्यापि महीपतेः प्रियव्रतस्य राजर्षेरङ्गस्यास्मत्पितुः पितुः ईदृशानां धान्येषां जस्य च भवस्य च अजस्य च भवस्य च प्रहरादस्य बलेश्चापि कृत्यमस्ति गदाभृता दौहित्रादीनृते मृत्योः शोच्यान् धर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्म्यहेतूना यत्पादसेवाभिरुचिस्तपस्विनां शेषजन्मोपचितं मलं धियः सद्यः क्षीणोत्यन्वः मेधति सति यथा पदाङ्गुष्ठविनिःश्रुता सरित् विनिर्धुता शेषमनोमलः पुमान् असङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतनः पुनर्न संसृतिं क्लेशवहां प्रपद्यते तमेव यूयं भजतात्मवृत्तिभिर्मनोवचः कायगुणैः स्वकर्मभिः अमायिनः कामदुगाङ्घ्रिपङ्कजं
यथाधिकारावसितार्थसिद्धयः असाविहानेकगुणो गुणोध्वरः पृथग्विधद्रव्यगुणक्रियोक्तिभिः सम्पद्यतेऽर्थाश्चैलिङ्गनामभिः विशुद्धविज्ञानघनः स्वरूपतः प्रधानकालाशयधर्मसङ्ग्रहे शरीर एष प्रतिपद्य चेतनां क्रियाफलत्वेन विभुर्विभाव्यते यथा नलोदारुषु तद्गुणात्मकः अहो ममामि वितरन्त्यनुग्रहं हरिं गुरुं यज्ञभुजामधीश्वरं स्वधर्मयोगेन यजन्ति मामका निरन्तरं छोडितले दृढव्रताः मा जातु तेजाः प्रभवेन्महर्दिभिर्तितिक्षया तपसा विद्यया च देदीप्यमाने जितदेवतानां कुले स्वयं राजकुलाद्विजानां ब्रह्मण्यदेवः पुरुषा पुरातनो नित्यं हरे यच्चरणाभिवन्दनात् आवाप लक्ष्मीं पायनीं यशो जगत्पवित्रं च महत्तमाग्रणीः यत्सेवया शेषगुहाशयः स्वराट् विप्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यतां पुमान् लभेतानतिवेलमात्मनः प्रसीदतोऽत्यन्तशमं स्वतः स्वयं यन्नित्यसम्बन्धनिषेव्यया ततः परं किमत्रास्ति मुखं हविर्भुजाम् अश्नात्यनन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं यन्मुखीज्यनामभिः न वै तथा चेतनया बहिष्कृते हुतासने पारमहंस्य पर्यगुः यद् ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौनसंयमैः समाधिना बिभ्रत्यार्थदृष्टये यत्रेदमादर्श इवावभासते तेषामहं पादसरोजरेणुर्माया बहेयाधिकिरीटमायुः यं नित्यदा बिभ्रत आसु पापं नश्यत् यमुं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणतेऽनुसम्पदा प्रसीदतां ब्रह्मकुलं गवां च जनार्दनः सानुचरश्च मह्यम्। श्री मैत्रेय उवाच इति ब्रुवाणं नृपतिं पितृदेवद्विजातीयः तुष्टुर्बुहृष्टमनसा साधुवादेन साधवः पुत्रेण जयते लोकान् इति सत्यवती श्रुतिः ब्रह्मदण्डहतः पापो यद्वेनोत्यन्तरतमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विविक्षुरत्यागात् सूनोः प्रह्लादस्यानुभावतः वीरवर्यपितः पृथिव्याः समाः सञ्जीव शाश्वती यस्येदृश्य अच्युते भक्तिः सर्वलोकैकभर्तरि अहो वयं ह्यद्य पवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथाः य उत्तम श्लोकोत्तमस्य विष्णु ब्रह्मण्यदेवस्य कथां व्यनक्ति नात्यद्भुतमिदं नाथ तवाजीव्यानुशासनं प्रजानुरागो महतां प्रकृतिः करुणात्मनाम् अद्य नस्तमसः पारस्त्वयोपासादितः प्रभो भ्राम्यतां नष्टदृष्टीनां
कर्मभिर्दैवसंगितैः नमो बिवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्मचत्रुमाविश्य बिभर्तीदं स्वतेजसा। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थ स्कंधे एकविंशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। आज के आनंद की जय। संत समाज की जय। सब भक्तन की जय। सब संतन की जय। जय जय श्री सीताराम। जय जय श्री राधे हनुमान जी महाराज की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्। जय हो गुरुदेव भगवान की। बोलो गुरुदेव भगवान की जय।